नमस्सर्वेभ्यः लघुसिद्धान्तकौमुद्याः अभ्यासचर्चावर्गे सर्वेषां स्वागतम्। एनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनेये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम्। पाणिनीय प्रवेशाय लघु सिद्धांत कौमुदी ये वक्त इच्छन्ति हस्तमुन्नयन्तु तो समाह्वयामि। अद्यतन अभ्यासः सन्ति इदानि प्रथमः अभ्यासः सूत्रं संधिं योजयेत। अरुणा भगिनी नमस्ते भगिनी। सुख औपायिकं सुक्वाउपायिके सुक्वाउपायिकं अत्र अकार औकारस्थाने औ आदेशः भवति पूर्वपरयोः। सो पूर्व यू नो हाउ डू आई से कथं कृत्वा सुक्वाउपायिकं सुक्वाय औकार औकार्यो स्थाने औकारः भवति एवं चेत् किम् सुखौपायिकं सुखौपायिकं केवलं तत्रैव विपरिणामः अकार औकार्यो स्थाने औकारः सुखौपायिकं सूत्रं वृद्धिसन्धि किम् वृद्धिसन्धि सूत्रं किम् अत्र अकार औकारयोः स्थाने औकारः भवति सुखौपायिकं वृद्धिरेचि इत्यनेन अन्तिमं रूपं सुखौपायिकं। धन्यवादः। धन्यवादः। चेम्बकलक्ष्मी भगिनी नमस्ते। राष्ट्र प्लस ऐक्यम वृद्धिरेचि इति सूत्रानुसारेण आत्परस्य ऐचि परे ऐकारे परे अकार ऐकारयोः स्थाने ऐकारः एकादेशः भवति। राष्ट्र प्लस ऐक्यम राष्ट्रैक्यम। समीचीनम्। अकार वृद्धिरेचि इत्यनेन अकार ऐकारयोः स्थाने ऐकारः राष्ट्रैक्यम्। धन्यवादः। उमा भगिनी डीएन उमा नमस्ते भगिनी। श्रूयते वा? नमस्ते श्रूयते। पापवृद्धिः एतत्तु आद्गुणः भवति। आद्गुणः इति सूत्रेण पूर्वपरयोः अकार ऋकारयोः स्थाने अर् इति एकादेशः भवति। आर् पापर् दिः पाप प्लस् रु रुद्धिः पापर् दिः पापर् दिः आद्गुणः इत्यनेन अकार ऋकारयोः स्थाने अकारः गुणः उरण्परः इत्यनेन रपरः भवति। अर् रपरः। धन्यवादः। अस्तु दीपा भगिनी दीपा शंकर दीपा शंकर नमस्ते। नमस्ते नमस्ते। अत्र पञ्चैते इति सति संधि कृत्वा संधिं कृत्वा पञ्चैते इति प्राप्तं। वृत्तिरेचि इति सूत्रेण पूर्वपरयोः अकार एकारयोः ऐकार आदेशः भवति। समीचीनम्। अकार वृद्धिरेचि इत्यनेन
अकार ऐकार्यो स्थाने ऐकार सुपंचैते गणपति स्वामी महोदय नमस्ते भगिनी अत्र तंडुले प्लस इदम् अत्र एकारयोः अयादि संधि रूपेण ऐकारः भवति तंडुलै इदम् अथवा तंडुल तंडुल इदम् अथवा तंडुल इदम् इति रूपौ भवति तत्र सूत्रं किं तंडुल इदम् हेत्वयवायावः अयादि आदेश निमित्तं हेत्वयवायावः यदा लोपः भवति तदा तत्र लोपशाकल्यस्य समीचीनं तण्डुले एकारः अस्ति प्रथमं एचोयवायावः इति न अयादेशः तण्डुल इदम् अपर अन्यस्मिन् पक्षे लोपशाकल्यस्य इत्यनेन विकल्पेन यकारलोपः तण्डुल इदम् इति आम् धन्यवादः कमला शेषाद्रि भगिनी नमस्ते मैम नमस्ते स्पष्ट उच्चारण आद गुण इति सूत्रेण उकारे परे अकारस्य अकारस्य परस्य पूर्वपरयोः अकार उकार स्थाने अकारः आद्गुणः एंड पुरन्द्रपरः इति परिभाषासूत्रेण रपरः भवति अतः स्पष्टोच्चारणम् रपरः कदा भवति ऋकारस्य स्थाने यदि आदेश भवति तदा रपरः भवति अत्र ऋकारः नास्ति हा हा ओके उकारस्थाने ओकारः आदेशः भवति अतः स्पष्टोच्चारणम् समीचीनम् स्पष्टो आद् गुणः इत्यनेन अकार उकारयोः स्थाने गुणः तत्र स्थानेन्तरतमः इत्यनेन उकारः स्पष्टोच्चारणम् धन्यवादः लक्ष्मीनारायणन् महोदय नमस्ते भगिनी नमस्ते वीर एकः वृद्धिरेचि इत्यनेन सूत्रेण पूर्वपरयोः अकार एकारयोः एका वृद्धिः ऐकारादेशः भवति वीरैकः समीचीनम् वृद्धिरेचि इत्यनेन अकारैकारयोः स्थाने वृद्धिः ऐकारादेशः वीरैकः वीरैकः इति लीलावती भगिनी लीला अन्म्यूट् कृत्वा वदतु भगिनि श्रूयते खलु इदानीम् आम् तस्य औरसः अकार औकार अस्ति अकार औकार परयोः औकारः एव आदेशः भवति वृत्तिरेचि इत्यनेन सूत्रेण किम् अन्तिमं सन्धिं कृत्वा तस्य ऊरसः समीचीनम्
वृद्धिरेचि औकारः एकादेशः तस्य औरसः धन्यवादः एमपी बालसुब्रमण्यन महोदय नमस्ते भगिनी नमस्ते नमस्ते कस्य प्लस इमे आद्गुणः इति सूत्रेण अकार इकारयोः स्थाने एकारः एकादेशः भवति कस्येमे भवति कस्येमे समीचीनं आद्गुणः अकार इकारयोः स्थाने एकारः एकादेशः कस्येमे धन्यवादः मैथिली भगिनी नमस्ते भगिनी सन्ति अमि अत्र इको यणचि इति सूत्रेण इकारस्य स्थाने अचि परे यणादेशः भवति अन्तिमपदं सन्त्यमि सन्त्यमि इकारस्य स्थाने यणादेशः स्यकारादेशः सन्त्यमि सन्त्यमि धन्यवादः धन्यवादः गणेशन महोदय श्रूयते वा आम् बालैः इति पदं तत्र बाल प्लस् एषा इति भवति इतिरेचि सूत्रेण आकार एकारयोः पूर्वपरयोः स्थाने ऐकारः आदेशः अभवत् अतः बालैषा ऐकारस्य स्थानिनो अकार एष एकार सो बाला प्लस आकार एकारो बाला प्लस एषा धन्यवादः प्रज्ञा भगिनी नमस्ते सोदासीन इत्यनेन सूत्रेण उकारादेशस्य स्थाने स्थानिनौ अकार उकारौ अकार उकार अतः स प्लस् उदासीन ओके हियर इट इज सा उदासीन इत्येव स इति न भवति सा उदासीन अत्र एतदेव what is intended is sa udasina okay sa plus sa api bhavitum arhati parantu atra tade vivakshitam sa iti raghavendra mohdya नमस्ते भगिनी नमस्ते पदमस्ति सत्यैतिह्यं बुद्धिरेचि इति सूत्रेण अवर्णात् एच् वर्णे परे पूर्वपरयोः अत्र ऐ पूर्वपरयोः स्थाने ऐकारः बुद्धिः एकादेशः भवति सत्य प्लस् ऐतिह्यम् समीचीनं सत्य ऐकार अत्र वृद्धिरेचि इत्यनेन ऐकारस्य स्थाने अकार ऐकारो सत्य प्लस् ऐतिह्यम् अत्र एवमपि भवितुम् अर्हति इत्यनेन सति प्लस् ऐतिह्यं सत्य ऐतिह्यं यदा
तादृश विवक्षा भवेत् एवमपि भवितुम् अर्हति सत्यमेव यू कैन स्प्लिट इट इन दी बोथ दीस वेज बेस्ड ऑन द व्हाट एवर इज इंटेंडेड फॉर सत्य प्लस ऐतिह्यम और सती प्लस ऐतिह्यम बेस्ड ऑन द कॉन्टेक्स्ट एंड व्हाट इज इंटेंडेड यू कैन स्प्लिट इट इन बोथ द वेज बोथ आर करेक्ट अस्तु भगिनी धन्यवाद धन्यवाद रामप्रसाद महोदय रामप्रसाद कौशिका अन्म्यूट कृत्वा वदतु नमस्ते भगिनी नमस्ते दर्शनौत्सुक्यम् इतः वृद्धिरेचि ये अनेन सूत्रेण अकार औकारयोः स्थाने औकारः एकादेशः भवति दर्शन प्लस औत्सुक्यम् औकारस्य स्थानिनौ अकार औकारौ सुदर्शन वृद्धिरेचि इत्यनेन सुदर्शन प्लस औत्सुक्यम् धन्यवादः शारदा भगिनी शारदाजी नमस्ते नमस्ते विन्दत्येषा वन् मिनिट् विन्दत्येषा अत्र विन्दति अधिकम् एषा इको यणति इति सूत्रेण इकार एकारस्थाने एकारः आदेशः भवति यकारस्य स्थानिनौ इकार यकारस्य स्थानि इकारः कोणस्य इत्यनेन तत्र यकार आदेशः अस्ति तस्य स्थानी कः इकारः सो व्हाट इज द फाइनल टू वर्ड्स यू गेट विन्दति अधिकम् एषा विन्दति प्लस एषा इकोनसि इत्यनेन यकार आदेशस्थानी इकारः विन्दति प्लस धन्यवादः सरिता जोशी श्रूयते वा हा महोष्यण्यम् अत्र वृद्धिसंज्ञा अस्ति महौष्यण्यम् अत्र वृद्धिसन्धिः अस्ति वृद्धिसन्धेः आकारस्य औकारस्य अनन्त स्थाने वृद्धिः भवति औ इति आदेशः महा औष्ण्यम् महौष्ण्यम् इत्येव वृद्धिरेचि इत्यनेन औकारस्य स्थानिनो आकार औकारो महा औष्ण्यम् धन्यवादः शिखर गौर महोदय नमस्कार महोदधि अत्र आद्गुण अनेन सूत्रेण पूर्वपरयो आकार उकारयो स्थाने ओकारादेश विच्छेदेन महा उदधि भवति
महा प्लस सॉरी माय मिस्टेक द आंसर इज ऑलरेडी क्लियर महा प्लस उदधिः चार गुणः इत्यनेन ओकारस्य स्थाने आकार उकार सुधा भगिनी श्रूयते वा आम श्रूयते हाँ महेश्वासः अत्र आगुणः इत्यनेन सूत्रेण एकारस्य स्थानिनौ आकार ईकारौ इति संधि विभाजनं कृत्वा महा प्लस इश्वासः आ प्लस ई इक्वल्स टू ए गुणसंधि सो व्हाट इज इट हाउ डू यू स्पेल इट महा प्लस इश्वासः इश्वासः समीचीनम् महेश आद्गुणः इत्यनेन एकारस्य स्थानिनौ आकार एकारौ महा प्लस इश्वासः धन्यवादः मैम इन दिस केस कैन वी आल्सो हैव महेशो प्लस आसः इको एनर्जी महेशो प्लस आसः देयर इट डजंट मेक एनी सेंस राइट It doesn't make any sense there. Okay, ma'am. Thank you. Dismiss it. Yeah. Mahaitishyam. Uma Devi Bhagini. Namaste, Bhagini. Mahaitishyam. महा प्लस ऐतिह्यम अकार एकार योहो स्थाने वृद्धिरेचि इति सूत्रेण ऐकारः एकादेशः भवति तो महा प्लस ऐतिह्यम ऐतिह्यम समीचीनम् तो वृद्धिरेचि इत्यनेन ऐकारस्य स्थानिनो आका वस्तुतः आकार अकार इत्यस्ति दोषेण आकार एकारयोः एकारः अपि भवितुम् अर्हति परन्तु अस्मिन् सन्दर्भे ऐकारः ऐकारः आदेशः भवति महा प्लस् ऐतिह्यम् ऐतिह्यम् या महा प्लस् ऐतिह्यम् महा प्लस् ऐतिह्यम् धन्यवादः विजयलक्ष्मी भगिनी अन्म्यूट कृत्वा वदता नमस्ते भगिनी अत्र एचो यवा यावः इति सूत्रेण एकारस्य स्थाने ऐ आदेशः भवति महै इदम् इति अनन्तरं यकार इकारयोः संहिता महैदम् इति महे इदम् इति विच्छेदः समीचीनम् अयादेशः ऐ आदेशस्य स्थानी एकारः सो महे प्लस् इदम् महे प्लस् इदम् धन्यवादः तो इदानीं अग्रिमे अस्ति अन्य सूत्रेणाम् अन्येषां सूत्राणाम् आधारेण पुनः सन्धियोजनम् उमा भगिनी अस्तु भगिनी श्रूयते वा आम् भार ऊहः भारौहः एतद्युट्सु इत्यनेन अकारस्य स्थाने ऊट् इति भवति अवर्णात् ऊटि परे
अकार उकारयोः स्थाने औकारादेशः भवति अन्तिमपदं भारौहः समीचीनं तत् सूत्रं एति एधत् युक्षु एति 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 एधत् युक्षु सकार उकारयोः परे उकारयोः स्थाने वृद्धिः एव आदेश वृद्धिः भवति स्थानेन्तरतम इत्यनेन औकारः सो भारौ भारौपः अस्तु धन्यवाद दीपा शंकर भगिनी नमस्ते उप प्लस एतु उपैतु वृद्धिरेचि इति सूत्रेण च एत्येधत्युत्सु इति सूत्रेण वृद्धि आदेशः भवति अकार एकारयोः पूर्वपरयोः स्थाने ऐकार आदेशः भवति अत्र सूत्रं तु एत्येधत्युत्सु एव द ऑपरेशन हियर द कार्य हियर इज वृद्धि इज हैपनिंग बट वी डोंट यूज वी डोंट अप्लाई वृद्धिरेचि सूत्र वी अप्लाई एत्येधत्युत्सु So we get vriddhi by etyadhatyutsu. Okay. Dhanyavad. So, etyadhatyutsu dhanyavad. Janena, akarat ejadi in dhatu. Pare vriddhi. So, aikaraha vriddhi bhavati upaitu. Ganapati Swami Mohade. नमस्ते अनु प्लस ई क्षणम् इति अस्ति अत्र यण् सन्देहे कारणात् उकारस्य स्थाने क्षम्यतां यण् सन्देहेन एचोय वायावः इत्यनेन सूत्रेण उकारस्य आम् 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 उकारस्य स्थाने आम् यण् सन्धेः एव उकारस्य स्थाने वकारादेशः भवति अन्वीक्षणम् इति आधारेण आम् कमला शेषाद्री भगिनी नमस्ते मैम एत्येधत् युट्सु इति सूत्रेण आत्परस्य एजाति इन् नो नाट् इन् धातु वाट् धातु एधते एद् धातोः परे पूर्वपरयोः स्थाने ऐकारः एका वृद्धिः भवति परन्तु आत्परः भवति अत्र अकारः अस्ति वा उपसर्ग बट् डू वी हाव् अकार अट् द एण्ड् नो सो एङि पररूपं मिलकम् There's actually nothing. This just sandhiyeva nasti atra. Okay, there is no condition for any sandhi to happen. Okay. So it is only gunakshara. Yes, gunakshara. It is just you just join the samedhati. That's all. Okay. So what should we say? सन्धिः नास्ति अत्र तावदेव ओके सो वी शुड जस्ट से दैट यस ओके मैम
So we should just say that there is a, it is only a gunitakshara, no sandhi. Ah, yes. Because sam does not have art. Ah, akara is not there simply. Yes. Okay, okay. Thank you, ma'am. लक्ष्मी नारायण महोदय अन्म्यूट कृत्वा वदन्तु. नमस्ते भगिनि. नमस्ते. श्रूयते वा? आम् श्रूयते. दित्य ऊहि हे मेघत्युत्सु इत्यनेन सूत्रेण पूर्वपरयोः अकार ऊकारयोः एका वृद्धिः आदेशः दित्यौ हि. समीचीनम्. एतेधत्युत्सु इत्यनेन ऊठ् परे वृद्धिः, सो औकारः आदेशः भवति दित्यौ हि. धन्यवादः. लीलावती भगिनी. एका एकम् अकार एकारयोः परे एकादेशः भवति, ऐकारे ऐकारः आदेशः भवति. वृद्धिसन्धिः भवति. वृद्धिरेचि इत्यनेन सूत्रेण एकैकम् इति भवति. समीचीनं. वृद्धिरेचि इत्यनेन अकार एकारयोः स्थाने वृद्धिः ऐकारः एकैकम्. समीचीनं. बालसुब्रह्मण्यन् महोदय. नमस्ते भगिनि. प्रति एचि अस्ति इको अणिचि इको एणचि इति सूत्रेण इकारस्य स्थाने यकारः आदेशः भवति प्रत्येचि. प्रत्येचि समीचीनम्. इको अणचि इत्यनेन इकारस्य स्थाने अणादेशः, यकारादेशः प्रत्येति. धन्यवादः. धन्यवादः. मैथिली भगिनी. आं भगिनि. प्र योगः एधे एतेधत्युत्सु इति सूत्रेण अकार एकारयोः ऐकारादेशः भवति प्रैधे अन्तिमरूपम्. समीचीनम्. एतेधत्युत्सु इत्यनेन वृद्धिः भवति, सो ऐकारः प्रैधे इति रूपम्. धन्यवादः. श्रूयते वा? आम्. अभि प्लस् उप प्लस् एति तत्र सन्धौ भवतः सन्धि भवतः. ओके. प्रथमसन्धिः उप प्लस् एति तत्र येङ्गीपररूपम् इति सूत्रस्य अपवादसूत्रः एतेतत् उत्सु इति सूत्रेण अकार एकारस्थाने ऐकारः एकादेशः भवति, अतः उप प्लस् एति उपैति इति भवति. अनन्तरम् अभि प्लस् उपैति तत्र इको एनचि इति सूत्रेण इकारस्य स्थाने यकारः आदेशः भवति, अतः
अभ्युपैति इति पदं भवति। समीचीनम्। द्वित्वम् अपि कर्तुं शक्नोति तत्र विना द्वित्वं तत् ओके सो फर्स्ट् यु केन् डू अभि प्लस् उप सो अभ्युप अण्ड् सो हौवर् यु केन् डू इट् सो बट् अल्टिमेट्लि वि गेट् द सेम् फार्म् सो अभ्युप यथा महोदय उक्तं एतत्सु इत्यनेन उप प्लस् एति सो ऐकारः वृद्धिः उपैति अभि प्लस् उपैति इको एनचि इत्यनेन अभ्युपैति सो फैनलि वि गेट् अभ्युपैति धन्यवादः आमां समीचीनं करेक्ट् प्रज्ञा भगिनी अन्म्यूट् कृत्वा वदतु अत्र द्वौ सन्धिः स्तः अनु प्लस् आ इकोयणचि इत्यनेन सूत्रेण उकारस्य स्थाने वकारादेशः भवति अतः अन्वा इति भवति तदनन्तरम् अन्वा प्लस् एधसे एत्येदत्युट्सु इत्यनेन सूत्रेण अन्वैधसे इति भवति समीचीनं सो सो प्रथमम् इको एनचि इत्यनेन उकारस्य स्थाने वकारादेशः अन्वा पुनः एत्येधत्युत्सु इत्यनेन अवर्णात् एध् धातोः परे वृद्धिः श्रीविकेट् वृद्धि ऐकारादेशः अन्वैधसे अन्वैधसे इति भवति धन्यवादः नौ वि हव् टु सूत्रं सन्धिं विभज्यत राघवेन्द्र महोदय नमस्ते भगिनी नमस्ते उपैमि इति पदमस्ति वृद्धिरेचि इति सूत्रेण अत्र उप प्लस् एचि इति पदविभजनं कृत्वा अन्तिमरूपम् अभवत् उपैमि इति वृद्धिरेचि अवर्णात् एचि परे पूर्वपरयोः वृद्धिः एकादेशः भवति इत्यस्ति अतः रूपं एत्येधत्सूट्स् इति भवति इत्यनेन ऐकारस्य स्थाने अकार अण्ड् एजादि एकार एजादि इन् धातु सो इट् इस् एमि इट् आक्चुलि सो उप प्लस् एमि सो वन् इफ् वन् आफ् दीस् दट् इस् एजादि इन् धातु और् एध् धातु द फार्म्स् आफ् एध् धातु और् ऊठ् इफ् दट् कम् we have to apply only this sutra and not vritti yes yes we apply only eti dhatu dhanyawad ramurti mahadevan mohode namaste namaste janaudha shruteva am shrut आम् जन उघः इत्यस्ति जन प्लस् ओघः जन उघः वृद्धिरेचि इति सूत्रेण अकार ओकारयोः स्थाने वृद्धिः औकारः भवति जन प्लस् ओघः जन उघः समीचीनं तत्र वृद्धिरेचि इत्यनेन औकारस्य स्थानौ अकार ओकार जन प्लस् ओघः रामनाथन् महोदय रामनाथन् आर् श्रूयते भगिनि
श्रूयते वा? श्रूयते. अभ्येदते अभि प्लस एदते अभिएदते इको यञ्चि सूत्रेण यकारस्थाने इकार आदेशक अभि प्लस एदते अभि प्लस एदते समीचीनम् यकार आदेशः अस्ति अस्य स्थाने स्थाने इकारः अभि प्लस एदते अभि प्लस एदते रामप्रसाद कौशिका नमस्ते भगिनी इतः दुग्धौधनः दुग्धः दुग्ध प्लस ओदन ओदनः वृद्धिरेचि सूत्रेण वृद्धिसन्धिः भवति समीचीनं वृद्धिरेचि इत्यनेन औकारस्य स्थानम् अकार ओकारो दुग्ध प्लस ओदनः धन्यवादः शारदा भगिनी भगिनी श्रूयते अत्र उपैमि इति पदस्य अनन्तरं पदद्वयं त्यक्तम् अस्ति प्रष्टौहः तस्य औदार्यं त्यक्तः अस्ति अस्तु अस्तु इदानीम् अवैति अवैति अत्र एत्येदत्युत्सु इति सूत्रेण अव प्लस् अवैति अकार एकारस्थाने द्वयोः स्थाने ऐकारः आदेशः अवैति अवैति अव प्लस् एति समीचीनम् इत्यनेन ऐकारस्य स्थानिनौ अकार एकारौ अव प्लस् एति धन्यवादः missed out we'll do that what is the prashtauha right sarita bhagini tasya udaryam dvayo okay I'm very sorry vaidase apra adhika we can do can you tell prashtauha ha ha shak ha kshameta ha prashtauha ha prashta missed out प्रष्टौहः अत्र प्रष्ट अधिक ऊहः तत्र एत्येदत्येत्सु इति सूत्रेण एत्येदत्योत्सु एत्येदत्योत्सु इति सूत्रेण उत्सु पृष्ठ अधिक ऊहः तत्र उट् आदेशः अस्ति तत्र वृद्धिः भवति उकारस्य स्थाने औकारः भवति पृष्ठ अधिक ऊहः पृष्ठ प्लस् ऊहः पृष्ठौह इत्यत्र एत्येधत्यूत्सुतनेन औकारस्य स्थानौ अकार ऊकार ऊठ सो पृष्ठ प्लस् ऊहः ओके सो प्रष्ट प्लस ऊहः इस द धन्यवादः शिखर गौर महोदय कैन यू से तस्य उदाहरणम् हेलो
तस्य उदार्यम् तस्य उदार्यं वदति वा तस्य उदार्यम् अत्र अत्र वृद्धिरेचि अनेन सूत्रेण तस्य धन उदार्यम् अत्र अकार औकार यो स्थाने औकार आदेश भवति चौकारस्य स्थानौ अकार औकारौ तस्य प्लस औदार्यम् तस्य प्लस औदार्यम् धन्यवादः श्री गीता टीवी हरि ओम भगिनी त्रैदसे प्र प्लस त्रैदसे सूत्रम एदत् यूट्सु अनेन सूत्रेण अकार एदसे धातुः अस्ति स्थाने ऐकारः आदेशः अभवत् ऐकारस्य स्थानिनौ अकार एद धातु सो प्र प्लस एधसे प्लस एधसे त्रैधसे धन्यवादः शिवसुब्रह्मण्यन् महोदय नमस्ते भगिनि विश्वौहः विश्व प्लस ऊहः एतत् उत्सुः इति सूत्रेण पूर्वपरयोः स्थाने कार उकार स्थाने वृद्धि एकादेशः भवति अतः विश्वौहः इति रूपं भवति एत्येतत् उत्सु इत्यनेन औकारस्य वृद्धेः स्थाने ऊठ आगमः सो विश्व प्लस ऊहः विश्वौह यस्य विश्व प्लस ऊहः धन्यवादः सुधा सतीश सुधा भगिनी तो अनम्यूट योरसेल्फ सुधा श्रीकांत भगिनी श्रूयते भगिनी आम श्रूयते पावनः अत्र एचो यवायावः इति सूत्रं विद्यते तस्मात् आव इति आदेशः क्रमशः स्थाने यथासङ्ख्यम् अनुदेश समानम् सो तस्मात् औ अ प्लस औ इति भवति स्थानिनौ अ प्लस औ तस्य आव् इति औ स्थाने उकारस्य स्थाने आव् इति आदेशः भवति समीचीनं सो आव् इति आदेशस्य स्थाने औकारः पौ प्लस् अनः धन्यवादः समीचीनं धन्यवादः सो ओवर् क्वशन् औपैकम् मीन्स् वाट् उपयोगविषये नो संथिङ्ग् सो संथिङ्ग् विच् इस् यूस् सुख प्लस् औपैकम् उपयुक् संथिङ्ग् रिलेटेड् टु दट् वृद्धिः अर्थः
We'll just check up. I'm not sure. So certain meanings of certain words, I'm not sure. So we'll Bhagini will update the answers. Aitihyam means tradition. So Aitihyam, we say, you know, in Tamil also we say Aitihyam is tradition. Ishwasaha is actually bow. Okay, dhanuhu jyathaha. So maha ishwasaha. Mahan ishwasaha yasya saha maheshwasaha. So maheshwasaha refer to a warrior. Okay. So ishwasaha is dhanuhu, the bow. One who has mahan, great bow is referred to mahe, the warrior. So maheshwasaha. Ishwasaha is dhanuhu. So maheshu plus asaha, yeah, so it doesn't make any sense. Prati plus eti. Tatra etyedatyutsu pravrtihi nastiva iti prashnaha. Etyedatyutsu tasya sutrasya nimit conditions kim nimitam kimasti at itiva. Avarnat etyedatyutsu pare. Tatra akara has to be there. Here it prati adra ikara hai vasti. So it actually qualifies for yan sandhi vandi. Here eti adra yutsu cannot apply because akara is not there. Odana means food, annam ityartha. Odanam means annam. So in the same case in abhyedhate also, they are also same thing. We have only, we can apply only iko and achi. What's the roopam of uhaha is the prashnaha. It's actually we'll, when we study the Shabda Prakaram, we'll know about this in detail. Actually, the Vah, there is a, we have no like Prashta Vah, Vishwa Vah. This actually Vishwa Vah. The Vah becomes Ukh because of some sutra. So it is actually the Vah that has become Ukh. Okay, now for now, we just know that it is, the Ukh is the Shabda. How that oof come from where it has come, about that we'll learn in the further classes. Praidhe arthaha kim arthaha kaha edhate itukte vardhate idyartha edhate to grow or to develop ityartha. So pra plus edhate praidhate means prakrishtena. So it's like vishesha, specially grow. So praidhe means uttama purusha ekavachanam. So I develop, I grow vartamana kala and uttama purusha ekavachanam. That is aham
मम वर्धनं भवति प्रकृष्टेन वर्धनं भवति इत्यर्थः महैदं तत्र महि प्लस् इदम् इत्यपि भवितुम् अर्हति वा इति प्रश्नः यदि महि प्लस् इदं तु महिदम् इति भवति अत्र तु अय इत्येव अस्ति महैदं सो अय आदेशस्य स्थाने एकारः एव भवति महेश्वासः इत्यत्र महान् इश्वासः अपि वक्तुं शक्यते वा मेबि बट् द वेरि पापुलर्ली द पापुलर् कनेटेशन् इस् महान् इश्वासः यस्य सः दट् इस् द वेरि फेमस् अण्ड् पापुलर् विग्रह वि यूस् महेश्वासः दट् इस् इन् भगवद्गीता आल्सो इट्स् देर् महेश्वासः विष्णुसहस्रम् आल्सो it is always in most of the context it is used in the sense of a warrior it is one who has the bow one who is very well versed in fighting and all that so mostly it is used in that context only somebody has said riddhi means growth fortune and all that So regarding this oop, we don't need to worry much about it because we'll be learning about it in detail in the later stages. So we can just, for now, we can just know this ooha. Oohaha, it's a part of a shabda. Okay, we can't say it is not a dhatu, it is a part of a shabda. Ishu is arrow only. So Ishu is arrow. Ishvasaha means bow, dhanuhu. Yeah. So somebody said Atra Shura Maheshvasa in Bhagavad Gita, it is there. Mahodadihi means Udadihi is ocean. Mahodadi is a greater ocean, I mean vast ocean or something. Okay. I think Bhagini must have clarified this. Uhaha is not a dhatu, how does it work? In the sutra eti ethat yutsu, only eti and ethati, only those two are only dhatu. Oot is separate. I mean, eti is ejadi in dhatu. And ed dhatu and oot is a separate it's not a dhatu it's a separate entity okay so Bhagini must have told this so I'm again repeating it so in vishvauha it is vishva plus uhaha only uhaha will become vishvauha So yeah, there are certain words given in this exercise which people have asked for the meaning. So Bhagini will be updating about that in the answer so we'll get an answer for that. So we'll wind up. तेनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनीये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारञ्च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं
पाणिनीय प्रवेशाय लघु सिद्धांत कौमुदीं। धन्यवादः।